ॐ वक्रतुण्ड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। श्रीमन्महागणाधिपतये नमः। ॐ श्री गुरुदेवाय नमः। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्री गुरुवे नमः। तस्मै श्री गुरुवे नमः। श्री गुरुचरणकमलेभ्यो नमः। ॐ ऐं ॐ ह्रीं ॐ श्रीं ॐ क्रीं श्री महात्रिपुरसुन्दर्यै नमः। त्रयाणां देवानां त्रिगुणजनितानामपि शिवे भवेत् पूजा पूजा तव चरणयोर्या विरचिता तथा हि त्वत्पादोद्वहनमणिपीठस्य निकटे स्थिता ये ते शश्वन्मुकुलितकरोक्तं समुकुटाः। शिवः शक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलस्पन्दितुमपि अतस्त्वामाराध्यां हरिहर विरञ्चादिभिरपि प्रणन्तुं स्तोतुं वा कथमकृते पुण्यः प्रभवति। तनीयां पांसुं तव चरणपङ्केरुहभवं विरञ्चिः सञ्चिन्वन् विरचयति लोकान् विकलम्। वहत्येनं शौरिः कथमपि सहस्रेण शिरसां हरः संक्षुत्यैनं भजति भसितोद्यूलनविधिम्। अविद्यानामान्तस्तिमिरमिहिरोद्वीपनकरी जडानां चैतन्यस्तबकमकरन्द श्रुतिझरी दरिद्राणां चिन्तामणिगुणनिका जन्मजलधौ निमग्नानां दंष्ट्रामुररिपुवराहस्य भवति। त्वदन्यः पाणिभ्याम् उभयवरदो दैवतगणः त्वमेकानेवासि प्रकटितवराभीत्यभिनया भयात् त्रातुं दातुं फलमपि च वाञ्छा समधिकं शरण्ये लोकानां तव हि चरणावेव निपुणौ। हरिस्त्वामाराध्या प्रणतजन सौभाग्यजननीं पुरा नारी भूत्वा पुररिपुमपि क्षोभमनयत् स्मरोऽपि त्वां नत्वा रतिनयनलेयेन वपुषा मुनीनामप्यन्तः प्रभवति हि मोहाय महताम्। धनुः पुष्पं मौर्वी मधुकरमयी पञ्चविशिखाः वसन्तः सामन्तो मलयमरुदायो धनरथः तथा एकः सर्वं हिमगिरिसुते कामपि कृपाम्। अपाङ्गात्ते लब्ध्वा जगदिदमनङ्गो विजयते। प्रणत्काञ्चीदामा करिकलभकुम्भस्तनभरा परिक्षीणा मध्ये परिणत शरच्चन्द्रवदना धनुर्बाणन् पाशं शृणमपि दधाना करतलैः पुरस्तां तास्तां नः पुरमथितुराहो पुरुषिका। सुधा सिन्धोर्मध्ये सुरविटपिवाटी परिवृते मणिद्वीपे नीपो पवनवति चिन्तामणिगृहे शिवाकारे मञ्चे परमशिवपर्यङ्कनिलयां भजन्ति त्वां धन्यः कतिचन चिदानन्दलहरीं। महिं मूलाधारे कमपि मणिपुरे हुतवहं स्थितं स्वाधिष्ठाने हृदिमर्त्यमाकाशमुपरि मनोऽपि भ्रूमध्ये सकलमपि भित्त्वा कुलपथं सहस्रारे पद्मे सहरहसि पत्या विहरसे। सुधाधारा सारैश्चरणयुगलान्तर्गलितैः प्रपञ्चं सिञ्चन्ति पुनरपि रसाम्यायमहसः अवाप्य स्वां भूमि भुजगनिभमध्योष्टवलयं स्वमात्मानं कृत्वा स्वपिशिकुलकुण्डे कुहरिणी चतुर्भिः श्रीकण्ठैः शिवयुवतिभिः पञ्चभिरपि प्रभिन्नाभिः शम्भोः नवभिरपि मूलप्रकृतिभिः त्रयश्चत्वारिंशद्दुषदलकलाशस्त्रिवलय त्रिरेखाभिः सार्धं तव चरणकोणाः परिणता। त्वदीयं सौन्दर्यं तुहिनगिरिकन्ये तुलयितुं कवीन्द्रः कल्पन्ते कथमपि विरञ्चि प्रभृतय यदालोक्योत्सुक्यामरललनायान्ति मनसा तपोभिर्दुष्प्रापापि गिरिशसायुज्यपदवीं नरं वर्षिण्यासं नयनविरसं नर्मसुजडं तवापाङ्गालोके पतितमनुधावन्ति शतशः गलद्वेणीबन्धाः कुचकलशविस्रस्तसिचया हठात् त्रोट्यत्काञ्चो विगलितदुकूला युवतयः क्षितौ 56 द्विशमधिकपञ्चाशुदके हुताशे 62 चतुरधिकपञ्चाशदनिले दिवि 62 मनसि च 64 ये मयूखास्तेषामपि प्युपरि तव पादाम्बुजयुगम् शरज्योत्स्ना शुभ्रां शशियुत जटाजूटमुकुटां वरत्रासत्राण स्फटिकघुटिका पुस्तककरां सकन्नत्वां नत्वा कथमिव सतां सन्निदधते मधुक्षीरद्राक्षा मधुरि मधुरीणा भणितयः कवीन्द्राणां चेतः कमलवन बालातपरुचिं भजन्ते ये स्वन्तः कतिचिदरुणामेव भवतिं विरञ्चिः प्रेयस्याः स्तरलतर शृङ्गारलहरी। गभीराभिर्वाग्भिर्विदधति सम्भारं जनममी सवित्रीभिर्वाचां शशिमणिशिलाभङ्गरुचिभिः वशिन्याधाभिस्त्वां सहजननि सञ्चिन्तयति यः सकर्ता काव्यानां भवति महतां भङ्गिसुभुगै वचोभिर्वाग्देवी वदन कमलामोदमधुरै तनुच्छायाभिस्ते तरुणतरणि श्रीसरिणिभिः दिवं शर्वामूर्वीमरुणिम निमग्नां स्मरति यः भवन्त्यस्यत्र यद्वनहर्णशालीननयनः सहोर्वश्यः वश्यः कति कति न गीर्वाणगणिकाः मुखं बिन्दुं कृत्वा कुचयुगमधस्तस्य ददधो हकारार्धं ध्यायेन् भर्मसि ते मन्मथकलाम् ससद्दः संक्षोभं नयति वनिता इत्यतिलघु त्रिलोकीमप्याशु भ्रमयति रविन्दुस्तनयुगान् किरन्तीमङ्गेभ्यः किरणनिकुरुम्बामृतरसं हृदि त्वामाधत्ते हिमकरशिलामूर्तिमिव यः सशर्पाणां दर्पं शमयत् शकुन्ताधिप इव ज्वरप्लोस्तान् दृष्ट्या सुखयति सुधासारसिरया तटीलेखातन्वीं तपन शशिवैश्वानरमयीं निषण्णां षण्णामपि कमलानां तव कलां महापद्माटव्यां मृदितमलमायेन मनसा महन्तः पश्यन्तो दधति परमालादलहरीं भवानी त्वं दासे मयि वितर दृष्टिं सकरुणाम् इति स्तोत्वं वाञ्छन् कथयति भवानी त्वमिति यः तदैवं त्वं तस्मै दिशसि निजसायुज्य पदवीं मुकुन्दः ब्रह्मेन्द्र स्फुटमुकुटनीराजितपदां त्वया हृत्वा वामं वपुरपरितृप्तेन मनसा शरीरार्द्रं शम्भो अपरिमतिशङ्के वृतमभूत् तथा हि त्वद्रूपं शकलमरुणाभं त्रिनयनं कुचाभ्यामानम्रं कुटिलशशिचूडालमुकुटं जगत्सुते धाता हरिरवति रुद्रः क्षपयते तिरस्कुर्वन्नेतत् स्वमपि वपुरीशस्तिरयति सदा पूर्वः सर्वं तदिदमनुगृह्णाति च शिवः तवाज्ञामालभ्य क्षणचलितयो भ्रूलतिकयो त्रयाणां देवानां त्रिगुणजनितानामपि शिवे भवेत् पूजा पूजा तव चरणयोर्या विरचिता तथा हि त्वत्पादोद्वहनमणिपीठस्य निकटे स्थिता ये ते शश्वन्मुकुलितकरोक्तं समुकुटा विरञ्चिः पञ्चत्वं व्रजति हरिराप्नोति विरतिं विनाशं कीनाशो भजति धनदो याति निधनं वितन्द्रा माहेन्द्री विततिरपि सम्मीलत् दृशां महासंहारेऽस्मिन् विहरति सती त्वत्पतिरसौ जपौ जल्पः शिल्पं सकलमपि मुद्रा विरचनं गतिः प्रादक्षिण्यं रमणमसनाद्याहुतिविधिः प्रणामः संवेशः सुखमखिलमात्मार्पणदिशः सपर्यः पर्यायः। तव भवतु यन्मे विलसितं धनाने दीनेभ्यः श्रियमनिशमाशानुषदृशिम् अमन्दं सौन्दर्य प्रकरमकरन्दं विकिरति तवास्मिन् मन्दारस्तबगसुभगे यातु चरणे निमज्जन्मञ्जीवः कर्णचरणैः षट्चरणतां सुधामप्यास्वाद्य प्रतिभयजरा मृत्युहरिणीं विपद्यन्ते विश्वे विदिशतं खाद्यादिविशदः करालं यक्ष्वेलं कबलितवतः कालकलना न सम्भोस्तन्मूलं जननि तव ताटङ्कमहिमा किरीटं वैरिञ्चं परिहर पुरः कैटभभिदः कठोरे कोटीरे स्खलसि जहि जम्भारिमकटुं प्रणम्रे श्वेतेषु प्रसभमुपयातस्य भवनं भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते चतुष्षष्ट्या तन्त्रैः सकलमभिसन्धाय भुवनं स्थितस्ततः सिद्धिः प्रसभवरतन्त्रे पशुपतिः पुनस्त्वर्निर्बन्धादखिलपुरुषार्थैकघटना स्वतन्त्रं ते तन्त्रं क्षितितलमवातीतरदिदं शिवः शक्तिः कामः क्षितिरतरविः शीतकिरणस्मरो हंस शक्रस्तदनु च परामारहरयः अमीहल्लेखाभिस्त्रिशिभिरवसानेषु घटिता भजन्ते वर्णास्ते तव जननि नामावयवतां स्मरं योनिं लक्ष्मीं त्रितयमिदमादे तव मनः निधायैके नित्ये निरवधि महाभोगरसिकाः जपन्ति त्वां चिन्तामणिगुणनिबद्धाक्षवलयाः शिवाग्नो जुवन्तः सुरविघृतधाराहुतिशतैः शरीरं त्वं शम्भो शशिमिहिर्वक्षोरुहयुगं त्वमात्मानं मन्ये भगवति नवात्मानमनघम् अतः शेषः शेषीत्ययमुभयसाधारणतया स्थितः सम्बन्धो वां समरसपरानन्दपरयो मनस्त्वं व्योमस्त्वं मरुदसि मरुत्सारथिरसि त्वमापस्त्वं भूमिः स्त्वयि परिणतायां न हि परं त्वमेव स्वात्मानं परिणमयितुं विश्ववपुषा चिदानन्दाकारं हरमहिषि भावेन बिभिषे तवाज्ञाचक्रस्थं तपन शशिकोटिद्युतिधरं परं शम्भुं वन्दे परिमिलिति पार्श्वं परचिता यमाराध्यन् भक्त्या रविशशिशुचीनाम विषये निरालोके लोके निवसति भालोकभवने विशुद्धौ ते शुद्ध स्फटिकविशदं व्योमजनकं शिवं सेवे देवी मपि शिवशमानव्यसनिनीं ययोः कान्त्या यान्त्या शशिकिरणशारूप्यशरणिं विदु तान्त्वर्ध्वान्ता विलसति चकोरीव जगति समुन्मीलत् संवीत कमलमकरन्दैकरसिकं भजे हंसद्वन्द्वं किमपि महतां मानसचरं यदालापादष्टादशगुणितविद्यापरिणतिः यदा दत्ते दोषा गणमखिलमद्भ्यः पय इव। तव स्वाधिष्ठाने हुतवहमधिष्ठाय निरतं तमीळे संवर्तं जननि महतीं तां च समयां यदा लोके लोकान् दहति महती क्रोधकलिले दयार्द्राया दृष्टिः शिशिरमुपचारं रचयति तटिद्वन्तं शक्त्या तिमिरपरिवृक्ति स्फुरणया स्फुरन्नानारत्नाभरणपरिणध्वेन्द्रधनुषं तव श्यामं मेघं कमपि मणिपूरेकशरणं निषेवे वर्षन्तं हरमिहिरतप्तं त्रिभुवनं तवाधारे मूले सहसमयया लास्य परया नवात्मानं वन्दे नवरस महाताण्डवनटम् उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयया सनाथाभ्यां जज्ञे जनकजननीम जगदिदं गतैर्माणिक्यत्वं गगनमणिभिः सान्द्रघटितं किरीटं ते हैमं हिमगिरिसुते कीर्तयति यः सनीरे यच्छाया क्षुर्णशबलं चन्द्रशकलं धनुः शौनासीरं किमिदमिति बध्नाति धिषणां धुनोतु ध्वान्तां नस्तुलितदलितेन्दीवर्वनं घनं स्निग्धं श्लक्ष्णं चिकुरनिकुरुम्बं तव शिवे यदीयं सौरभ्यं सहजमुपलब्धुं सुमनसः वसन्त्यस्मिन् मन्ये बलमथन वाटी विटपिनाम् वहन्ति सिन्दूरं प्रबलकबरी भारतिमिरा दिशां बिन्दैर्बन्दीकृतमिव नवीनार्ककिरणं तनोतु क्षेमं नस्तव वदन सौन्दर्यलहरी परिवाहस्त्रोतः सरिणिरिव सीमान्तसरणीः अरालः स्वाभाव्यानलिकुलहसश्रीभिर्लकैः परीतं ते वक्त्रं परिहसति पङ्केरुहरुचिं दरस्मेरे यस्मिन् दशनरुचि किञ्जल्करुचिरे सुगन्धौ मद्यन्ति स्मरमथन चक्षुर्मधुलिह ललाटं लावण्यं द्युतिविमलमाभाति तव द्वितीयं तन्मन्ये मुकुटघटितं चन्द्रशकलं विपर्यासन्यासावुभयकृतसन्धानमयतः सुधालेपस्फूर्तिः परिणमतिराकाहिमकरः भ्रुवौ भुग्ने किञ्चित् भुवनभयभङ्गव्यसनिनी त्वदीये नेत्राभ्यां मधुकररुचिभ्यां धृतगुणे धनुर्मन्ये सव्येत्तरकरगृहीतं रतिपतेः प्रकोष्ठे मुष्टौ च स्थगयति निगूढान्तरमुमे अहः सूते सव्यं तव नयनमर्कात्मकतया त्रियामावामं मे सृजति रजनीनायकममुं तृतीयादिष्टिस्ते दरदलति हेमाम्बुजरुचिः समाधत्ते सन्ध्यां दिवसनिशयोरन्तरचरीं विशाला कल्याणी स्फुटरुचिरयोध्या कुवलयै कृपाधाराधारा किमपि मधुरा भोगवतिका अवन्ती दृष्टिस्ते बहुनगरविस्तारविजया ध्रुवं तक्तन्नाम व्यवहरणयोग्या विजयते। कवीना सन्दर्भः स्तबकमकरन्दैकभरितं कटाक्षव्याक्षेप भ्रमरकलभौकर्णयुगलम् अमुञ्चन्त्यो दृष्ट्वा तव नवरसास्वादतरलो वसूयात् संसर्गानलिकनयनं किञ्चिदरुणम्। शिवे शृङ्गारार्द्रा तदितरमुखे कुत्सनपरा शरोषा गङ्गायां गिरिशनयने विस्मयवती हरा हीभ्यो भीता सरसिरुह सौभाग्यजननी सखीषु स्मेराते मयि जयतु दृष्टिः शकुरुणा। गते कर्णाभ्यर्णं गरुत इव पक्ष्माणि दधति पुरां भेतुश्चित्त प्रसमरसभेद्रावणफले इमे नेत्रे गोत्राधरपतिकुलोक्तं सकलिके तवाकर्णकृष्ट स्मरशर विलासं कलयत विभक्तत्रैवर्ण्यं व्यतिकरित नीलाम्बुजतया विभाति त्वन्नेत्र त्रितयमिदमीशानदयिते पुनः स्रष्टुं देवान् रुहिण हरिरुद्रानुपरताम् रजः सत्त्वं बिभ्रक्तम इति गुणानां त्रयमिव पवित्रीकर्तुं नः पशुपतिपराधीनहृदये दयामित्रैर्नेत्रैररुणधवलश्यामरुचिभिः नदः षोडो गङ्गा तपनतनयेति ध्रुवममुं त्रयाणां तीर्थानामुपनयसि सम्भेदमनघे। तवापर्णे कर्णे जपनयन पैशून्यचकिता निलीयन्ते तो ये नियतमनिमेषाः शफरिकाः यं च श्रीबद्धच्छदपुटकवाटं कुवलयं जहाति प्रत्यूषे निशि च विघटय्य प्रविशति। निमेषोन्मेषाभ्यां प्रलयमुदयं याति जगति तवेत्याहुः सन्तो धरणिधर राजन्यतनये त्वदुन्मेषच्छातं जगदिदमशेषं प्रलयतः परित्रातुं शङ्के परिहृतिन्मेषास्तव दृशः दृशाद्राधीयस्यादरदलितनीलोत्पलरुचा दवीयान् संदीनं स्नपय कृपया मामपि शिवे। अनेनायं धन्यो भवति न च ते हानिर्यता वने वाहम्रे वा समकरनिपातो हिमकरः। अरालं ते पाली युगलमगराजन्यतनये न केशामादत्ते कुसुमशरकोदण्डकुतुकं तिरश्चीनो यत्र श्रवणपथमूलाङ्गविलसत् अपाङ्गव्यासङ्गो दिशति शरसन्धानधिषणाम्। स्फुरद्गण्डाभोग प्रतिफलितताटङ्कयुगलं चतुश्चक्रं मन्ये तव मुखमिदं मन्मथरथं यमारूयद्रूयति अवनिरथमर्केन्दुचरणं महावीरो मारः प्रमथपतये सज्जितवते। सरस्वत्याः शुक्ति अमृतलहरी क्रोशलहरी पिबन्त्यः शर्माणि श्रवणचुलुकाभ्यामविरलं चमत्कारश्लाघा चलितशिरसः कुण्डलगणौ झणस्कारैस्तारैः प्रतिवचनमाचष्ट इव ते। असौ नासावंशः स्तुहिनगिरिवंशध्वजपटी त्वदीयो नेदीयः फलतु फलमस्माकमुचितम्। वहत्यन्तर्मुक्ताः शिशिरतरनिःश्वासघटिताः समृद्ध्यायस्तांसां बहिरपि च मुक्ता मणिधरः प्रकृत्या रक्त्यायास्तव सुदति दन्तक्षदरुचेः प्रवक्षे सादृश्यं जनयतु फलं विद्रुमलता क्व बिम्बं दिग्बिम्बं प्रतिफलन रागादरुणितं तुलामध्यारोढुं कथमिव न लज्जेत कलया। स्मितज्योत्स्नाजालं तव वदन चन्द्रस्य पिबतां चकोराणामासीत् अतिरसतया चञ्चुजडिमा अतस्ते शीतांशोरमृतलहरीमाम्लरुचयः पिबन्ति स्वक्षन्दं निशि निशि भृशं काञ्जिकधिया। अविश्रान्तं पत्युर्गुणगणकथाम्रेडनजडा जपा पुष्पच्छाया तव जननि जेवा जयति सा यदग्रासीनायाः फटिकदृशदच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। रणे जित्वा दैत्यान् अपहृतशिरस्त्रैः कवचिभिः निवृत्तैः त्रिपुरहर निर्माल्य विमुखैः विरञ्चीन्द्रौपेन्द्रैः शशिशिशिरकर्पूरधवला विलिप्यन्ते मातः स्तव वदन ताम्बूलशकलाः। विपञ्चा गायन्ति विविधमपदानं पशुपतेः त्वया रब्धे वक्तुं स्खलितवचसा साधुवचने तदीर्यैर्माधुर्यैरपलपिततन्त्री कलरवां निजां वीणां वाणी निचुलयति चोलेन निवृतम् कराग्रेण स्पृष्टं तुहिनगिरिणावत्सलतया गिरीशेनोदस्तं महुरधर पानाकुलतया करग्राह्यं शम्भोर्मुखमुकुरवृत्तं गिरिसुते कथं कारं ब्रूमः स्तव चिबुकमौपम्यरहितं भुजाश्लेषान्नित्यं पुरदमयितोः कण्टकवती तव ग्रीवा धत्ते मुखकमलनाल श्रियमियं स्वतः श्वेता काला गरुबहुलजम्बालमलिना मृणालीलालित्यं वहति यदहो हारलतिका गले रेखास्तिस्त्रो गतिगमक गीतैक निपुणे विवाहव्यारत्व त्रिगुणगुण संख्या प्रतिभुवः विराजन्ते नाना विधि मधुर रागाकर भुवां त्रयाणां ग्रामाणां स्थित नियम सीमा न इव ते मृणाली मृद्वीनां तव भुजलतानां च तृष्णां चतुर्भिः सौन्दर्यं सरसिज भवः स्तौति वदनैः नखेभ्यः सन्त्रस्यन् प्रथमदमनादन्धकरिपोः चतुर्णां वक्त्राणां सममभयहस्तार्पणधिया नखानामुद्यौतैः नवनलिन रागं विहसतां कराणां ते कान्तिं कथय कथयामः कथमुमे कयाचित्त्वा साम्यं भजतु विधया हस्तकमलं यदि क्रीडल्लक्ष्मी चरणतललाक्षारुणदलं समं देवी स्कन्द विपवदन पीतं स्तनयुगं तवेदं न खेदं हरतु सततं प्रश्नुतमुखं। यदा लोक्योच्छङ्काकुलितहृदयो हास्यजनकः स्वकुम्भौ हेरम्बः परिमृशति हस्तेन झटिति। अमूते वक्षोजौ अमृतरसमाणिक्यकुतुपौ न सन्देहस्पन्दो नगपतिपताके मनसि नः। पिबन्तौ तौ यस्मान्नविदितवधूसङ्गमरसौ कुमारावत्तापि द्विरदवदन कौञ्च दमनौ। वहत्यम्बस्तम्बे रमदनुजकुम्भ प्रकृतिभिः समारब्धां मुक्तामणिभिर्मलां हारलतिकाम्। कुचा भोगो बिम्बाधररुचिभिरन्तः शबलितां प्रतापभ्यां मिश्रां पुरविजयिनः कीर्तिमिव ते। तव स्तन्यं मन्ये तुहिनगिरिकन्ये हृदयतः पयः पारावारः परिवहति सारस्वत इव। दयावत्या दत्तं द्रविणशिशुरास्वाद्य तव यत् कवीनां प्रौढानाम् अजनिकमनीयः कवयिता। हरः क्रोधज्वालावलिभिर्वलीढेन वपुषा गभीरे तेनाभिसरसि कृतशङ्गो मनसिजः। समूतस्थः तस्मादचलतनये धूमलतिका जनस्तां जानीते तव जननि रोमावलिरिति। यदेत्कालिन्दी तनुतरतरङ्गाकृति शिवे कृशे मध्ये किञ्चिज्जननि तव तद्भाति सुधियाम्। विमर्दान्दन्योन्यं कुचकलशयोरन्तर्गतं तनुभूतं व्योम प्रविशदिव नाभीं कुहरिणीम्। स्थिरो गङ्गावर्तः स्तनमुकुलरोमावलिलता निजावालं कुण्डं कुसुमशरतेजो हुतभुजः। रतिर्लीलागारं किमपि तव नाभिं गिरिसुते बिलद्वारं सिद्धेर्गिरिशनयनानां विजयते। निसर्गक्षीणस्य स्तनतटभरेण क्लमजुषो नमन्मूर्तेर्नाभौ वलशिशन कैस्त्रुट्यत इव। चिरं ते मध्यस्य त्रुटिततटनीतीरतरुणा समावस्थस्थेनो भवतु कुशलं शैलतनये। कुचौ सद्यः स्विग्धतटघटितकूर्पासभिदुरौ कषन्तौ दोर्मूले कनककलशाभौ कलयता तव त्रातुं भङ्गादुदरमलग्नं तनुभुवा त्रिदानत्तं देवी त्रिवलिलवलीवल्लिभिरिव। गुरुत्वं विस्तारं क्षितधरपतिः पार्वती निजान्नितं वादाक्षिद त्वयि हरणरूपेण निदधे। अतस्ते विस्तीर्णो गुरुर्यमशेषां वशुमतिं नितम्बप्राग्भारः स्थगयति लघुत्वं नयति च। करीन्द्राणां शुण्डान् कनककदलीकाण्डपटलिं उभाभ्यामुरुभ्याम् उभयमपि निर्जित्य भवति। सुवृक्ताभ्यां पत्युः प्रणतिकठिनाभ्यां गिरिसुते विजिज्ञे जानुभ्यां विबुधकरिकुम्भद्वयमपि। पराजेन्तुं रुद्रं द्विगुणशरगर्भौ गिरिसुते निषङ्गौ जङ्घे ते विषमविषखो बाणमकृत यदग्रे लक्ष्यन्ते दशशरफलाः पादयुगली नखाग्रः छद्मानः सुरमकुट शाणोघनिशिताः श्रुतीनामूर्धानो ददति तव यौशेखरतया ममाप्येतौ मातः शिरसि दयया धेहि चरणौ ययोः पाद्यं पाथः पशुपति जटाजूटतटनी ययो लाक्षालक्ष्मी अरुण हरिचूडामणिरुचिः। नमो वाकं ब्रूमो नयनरमणीयाय पदयोः तवास्मै द्वन्द्वाय स्फुटरुचिरशालक्तकवते असूयत् यत्यन्तं यदभिहननाय स्पृहयते पशूनामीशानः प्रमदवनकङ्केलितरवे मृषाकृत त्वा गोत्रः स्खलनमथ वैलक्ष्यनमितं ललाटे भर्तारं चरणकमले ताडयति ते चिरादन्तः शल्यं दहनकृतमुन्मीलतवता तुलाकोटिक्वाणैः किलकिलितमीशानरिपुणा हिमानी हन्तव्यं हिमगिरितटाक्रान्तिचतुरौ निशायां निद्राणं निशि च परभागे च विशदौ परं लक्ष्मीपात्रं श्रियमतिसृजन्तौ शमयिनां सरोजं त्वत्पादौ जननि जयतश्चित्रमिह किम्। पदं ते कान्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीखर्परतुलां कथं वा हस्ताभ्याम् उपयमनकाले पुरभिदा यदा दायान्यस्तं त्रिषदि दयमानेन मनसा न खैर्नाकस्त्रीणां करकमलसङ्कोचशशिभिः तरूणां दिव्यानां हसत इव ते चण्डिचरणौ फलानि स्वस्थेभ्यः किसलयकराग्रेण ददतां दरिद्रेभ्यो भद्रां श्रियमनिशमहन्नाय ददतो यदा काले मातः कथय कलितालक्तकरसं पिबेयं विद्यार्थी तव चरणनिर्णे जनजलं प्रकृत्या मूकाना अपि च कविता कारणतया यदा धत्ते वाणी मुखकमलताम्बूलरसतां पदन्यासक्रीडा परिचयमिवारब्धुमनसः चरन्तस्ते खेलं भवनकल हंसा न जहति स्वविक्षेपे शिक्षां सुभगमणिमजीररणितः शलादाक्षक्षाणं चरणकमलं चारुचरिते गतास्ते माञ्चात्वं द्रुहिण हरिरुद्रेश्वरभृतः शिवः स्वच्छाया घटितकपटप्रच्छदपटः त्वदीयानां भासं प्रतिफलनरागारुणतया शरीरी शृङ्गारो रस इव दृशां दोग्धिकुतुकम् अरालाकेशेषु प्रकृतिसरला मन्दहसिते शिरीषाभाचिक्ते दृशदिवि कठोरा कुचतटे भृशं तन्वी मध्ये पृथुरपिवरारोह विषये जगत्त्रातुं शम्भोर्जयति करुणा काचिदरुणा समानीतः पद्भ्यां मणिमुकुरतामम्बरमणि। भयादास्यादन्तः स्मितकिरणश्रेणीमसृणः समानीतः पद्भ्यां मणिमुकुरतामम्बरमणिः भयादास्यादन्तः स्तिमितकिरणश्रेणीमसृणः दधाति त्वद्वक्त्र प्रतिफलनमश्रान्तविकचं निरातङ्कं चन्द्रां निजहृदयपङ्केरुहमिव। कलङ्कः कस्तूरी रजनिकरबिम्बं जलमयं कलाभिः कर्पूरैर्मरकतकरण्डं निबिडतम् अतस्त्वद्भोगेन प्रतिदिनमिदं रिक्तकुहरं विधिर्भूयो भूयो निबिडयति नूनं तव कृते। पुरारातेरन्तः पुरमसि ततस्त्वच्चरणयोः सपर्यामर्यादा तरलकर्णानां सुलभा तथाप्येते नीताः शतमखमुखासीद्धमतुलां तव द्वारोपान्तस्थितिभिर्माध्याभिर्मराः। कलत्रं वैधात्रं कति कति भजन्ते न कवयः श्रियो देव्यः को वा न भवति पतिः कैरपि धनैः महादेवं हित्वा तव सति सतीनाम चरमे कुचाभ्यामासङ्गः कुर्वकतरोरप्यसुलभः। स्वदेहोद्भूताभिघृणिभिर्णिमाध्याभिर्भितो निषेप्यं नित्ये त्वाम् अहमिति सदा भावयति यः किमाश्चर्यं तस्य त्रिनयन समृद्धिं त्रिनयतः महासंवर्ताग्निर्विरचयति नीराजनविधिं गिरामाहुर्देवीं गृहिणगृहिणीमागमविदे। हरेः पत्नीं पद्मां हरसहचरीमत्रितनयां तुरीया कापि त्वं दुरधिगमनिः सीम महिमा महामाया विश्वं भ्रमयसि परब्रह्म महिषी। समुद्भूतस्थूलस्तनभरमुरश्चारुहसितं कटाक्षे कन्दर्पः कतिचन कदम्बद्युतिवपुः हरस्यस्त्वद्भ्रान्तिं मनसि जनयन्ती स्वमिबला भवत्या ये भक्ताः परिणतिर्मीशामियमुमे। सरस्वत्या लक्ष्म्या विधिहरसपत्नो विहरते रते पातिव्रत्यं शिथिलयति रम्येण वपुषा चिरं जीवन्नेव क्षपित पशुपाश व्यतिकरः परब्रह्माभिख्यं रसयति रसन्तद्भजनवान् निधे नित्यस्मेरे निरवधि गुणे नीति निपुणे निराघाटज्ञाने नियमपरचित्तैकनिलये नियत्या निर्मुक्ते निखल निगमान्तस्तुतपदे निरातङ्के नित्ये निगमय ममापि स्तुतिमिमाम्। प्रदीपज्वालाभिर्दिवसकरनीराजनविधिः सुधासूतश्चन्द्रोपलजलवैर्यर्घ्यरचना स्वकीयैरम्भोभिः सलिलनिधिसौहित्यकरणं त्वदीयाभिर्वाग्भिस्तव जननि वाचां स्तुतिरियम्। त्रयाणां देवानां त्रिगुणजनितानाम् अपि शिवे भवेत् पूजा पूजा तव चरणयोर्या विरचिता। तथा हि त्वत्पादोद्वहनमणिपीठस्य निकटे स्थिता ये ते शश्वन् मुकुलितकरोक्तं समुकुटा। नमस्ते नमस्ते विभो विश्वमूर्ते नमस्ते नमस्ते चिदानन्दमूर्ते नमस्ते नमस्ते तपोयोगगम्य नमस्ते नमस्ते श्रुतिज्ञानगम्य नमस्ते नमस्ते विभो विश्वमूर्ते। ॐ शान्तिः। हरि ओम् तत्सत्।